देवी नारायणीयं प्रथमदशकः देवी महिमा। यस्मिन्निदं यत इदं यदिदं यदस्मात् उत्तीर्णरूपमभिपश्यति यत्समस्तं नो दृश्यते च वचसां मनसश्च दूरे यद्भाति चादिमहसे प्रणमामि तस्मै। न स्त्री पुमान् न सुरदैत्यनरादयो न क्लीबं न भूतमपि कर्म गुणादयश्च भूमं स्वमेव सदनाद्य विकार्यनन्तं सर्वं त्वया जगदिदं विततं विभाति रूपं नतीपि बहुरूपमृदात्तशक्तिः नाट्यं तनोषि नटवत् खलु विश्वरङ्गी वर्षाणि ते सरसनाट्यकला विलीना भक्ता अहो सहृदया क्षणवन्नयन्ति रूपानुसारि खलु नाम ततो बुधैस्त्वं देवीति देव इति चासि निगद्यमाना देव्यां त्वयैर्यस उमा कमलाथवाग्वा देवी तु षण्मुख उमापतिरच्युतो वा त्वं ब्रह्मशक्तिरपि धातृरमेष रुद्रैः ब्रह्माण्डसर्गपरिपालनसंहृतिश्च राज्ञैव कारयसि सुभ्रुनिजाज्ञयैव भक्तेष्वनन्यशरणेषु कृपावती च माता करोति तनयस्य कृते शुभानि कर्माणि तस्य पतने मृषमेति दुःखम् वृद्धौ सुखं च तव कर्म नापि दुःखम् त्वं ह्येव कर्मफलदा जगतां विधात्री सर्वत्र वर्षसि दयामत एव वृष्ट्या सिक्तः सुबीज इव वृद्धिमुपैति भक्तः दुर्बीजवद्व्रजति नाशमभक्त एव त्वं निर्गुणा न विषमा न च लोकमातः सर्वोपरीश्वरि विभाति सुधा समुद्रः तन्मध्यतः परिवृते विविधैः सुदुर्गैः क्षत्रायते त्रिजगतां भवती मणिद्वीपा आख्ये शिवे निजपदे हसिताननास्ते यस्ते पुमानमिदधाति महत्त्वमुच्चैः यो नाम गायति शृणोति च ते विलज्जः यश्चातनोति वृषमात्मनिवेदनन्ते स स्वान्यघानि विधुनोति यथा तमोर्कः त्वां निर्गुणाञ्च सगुणाञ्च पुमान् विरक्तो जानाति किञ्चिदपि नो विषयेषु सक्तः ज्ञेया भवत्वमिह मे भवतापहन्त्रीं भक्तिं ददस्व वरदे परिपाहि मां त्वम् इति देवी महिमा प्रथमदशकः सम्पूर्णम्।